శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పతః శృण्वन्नोतिभिस्सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरि ओम्. सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यश्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपाधर्स्यामृतं दिवि त्रिपाधूर्ध्वमुदहीत् पुरुषः पादोऽस्येहाद्भवात् पुनः तथो विश्वं व्यक्रामदे शासनानशने अपि तस्माद्भिराडजायत विराजो अधिपूरुषः स जाधो अत्यरिश्चद पश्चाद्भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदा वसन्तो अस्यासीधाज्यम् ग्रीष्मयत्मः शरद्धविः सप्तास्यासन् परिधयः त्रिशब्दः समिदः कृताः देवायत्यज्ञं तन्वानाः अभद्नन् पुरुषं पशुं तं यज्ञं बर्हिषिः प्रोक्षन् पुरुषं जातमहृतः तेन देवा अयजन्ता साध्यार्षयश्च ये तस्मादिज्ञात् सर्वहुतः संवृतं पृषदाज्यम् पशुगस्तागुश्चक्रे वायव्याने आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वहुतः रुजः सामानि जज्ञिरे छन्दागुंसि जज्ञुरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो हजज्ञुरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताप्यकल्पयन् मुखं किमस्य कौ बाहू काभूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः हृदः ऊरू तदस्य यत्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादीन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्याम् आसीदन्तरिक्षम् शीर्ष्णौद्यौ समवर्तत पद्भ्याम् भूमिर्दिशस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्तधीरः नामानि हृत्वाभिवदनयशास्ते धादा पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिसहस्रतः त्वमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमैदन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः श्वसन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतपृथिव्यैरथा आक्ष विश्वकर्मणः समवर्ततादि
तस्य द्वष्टा विदधद्रूपमेदे तत्पुरुषस्य विश्वमाजानमगृहे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवदे नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीषीणां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये रुजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वते ह्रीष्टते लक्ष्मीष्टपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् ऋषं मनिषान सर्वं मनिषान सर्वं मनिषान तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् अन्नोऽस्तु द्विपदेः सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय च गोत्रणाय च नमः आधार्याय च लाभ्याय च नमः शक्याय च वेन्याय च नमः शगत्याय च प्रवाह्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् तञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमरसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विष्पं च मे महश्च मे दम्भिश्च मे ज्ञात्रं च मे सूश्च मे मृदोश्च मे श्रेयं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे शुभं च मे शकिनं च मे शुषा च मे सुधिनं च मे ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः जय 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 हे गजानना पार्वती
శేష శయన నారాయణ నారాయణ వేద పారాయణ
విశ్వరాంబా ప్రియ भगवते वासुदेवाय नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय नमो भगवते रामरूपाय नमो भगवते रामरूपाय नमो भगवते
सर्वधर्म प्रिय साई रूपाय सर्वधर्म प्रिय साई रूपाय नमो भगवते वासुदेवाय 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 राम रहीम कृष्ण करी सीत बोधनाती राम रहीम कृष्ण करी सीत बोधनाती सर्वधर्म प्रिय साई देवाय सर्वधर्म प्रिय साई देवाय नमो भगवते वासुदेवाय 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 वनमाली राधा रमणा गिरधारी गोविंदा राधा रमणा गिरधारी गोविंदा वनमाली राधा रमणा गिरधारी गोविंदा राधा रमणा गिरधारी गोविंदा नीलमेघ सुंदरा नारायण गोविंदा सुंदरा नारायण गोविंदा वनमाली राधा रमणा गिरधारी गोविंदा राधा रमणा गिरधारी गोविंदा वंदे मंदरा भानुकोटि सुंदरा भानुकोटि सुंदरा गोप नारायण गोविंदा गोप नारायण गोविंदा गोप नारायण वनमाली राधा रमणा गिरधारी गोविंदा शांति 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 समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा